श्वधावति पवित्रे परिशिच्यते उक्तेर्यज्ञेश वर्धते आपो वाजरिकं सर्वं यस्या भूतान्यापः प्राणावापः पशवापो अन्नवापो अष्टमापः सर्वं सम्राडाश्चम सर्वा देवता आपो भूर्भुवस्य वरापवो गंगे च मुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधं कुरु आयान्तु श्री महागणाधिपति देवता दुर्दक्षैकारकाः कलशोदकेनेव पूजाद्रव्याणि संप्रोक्ष्य देवम् आत्मानं संप्रोक्ष्य असनेते पुनरस्म सुचक्षुपुनः प्राणमेहनो देहभोगं जोक्पस्येम सूर्यमुच्चरं तव नमते मृडयान स्वस्ति अमृतमयी प्राणाः अमृतमाप प्राणाः न्यावजराः स्थानमः पैते महागणाधिपतिदेवतायै नमः प्राणप्रतिष्ठापन मुहूर्त शुभमुहूर्तो अस्तु श्री महागणाधिपतिदेवतायै नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि नवरत्नगजर सिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमन्यं समर्पयामि शुद्धोदकस्थानं समर्पयामि आपोहिष्टामजोपवस्थान पूज्यतराधन महिरण चिक्षते यावस्य परमोर्धस्य बाजे देहन उषतेरवमादरः तस्मारङ्गमामव यस्य क्षया जन्वद आपो जनयदाजनः शुद्धोदकस्थानं समर्पयामि स्क्रिप्टुनु नेक्स्ट क्लाप కొట్టేది ఏమని చెప్పు ఓం తప్ప సార్ ओम ज्येष्ठाजन्महवस्त्रम अभिवस्त्रासौतनान्येरुषाभिजनसुतिगा पूजमानाः अभिचन्द्रावर्तमेनो हिरण्याभ्यस्वनदनो देवसोम वस्त्रयज्ञ अवसरार्थं पुष्पं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यस्सहजं पुरस्तात् आयुष्यपक्रियं प्रथमं शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतार्थं पुष्पं समर्पयामि गन्धद्वारान्तरादर्शां नित्यपुष्टाङ्करेशनीम् ईश्वरीगं सर्वभूतानां तामिहोपहवये श्रियं चन्दनपुष्पं समर्पयामि आजनेते पराजने दूर्वारोहन्त पुष्पनेः अर्धाश्चमण्डलीकानि समुद्रस्य गृहाय मे अलङ्करणार्थम् अक्षरां समर्पयामि ओं सुमुखाय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णकाय नमः लम्बोदराय नमः ओं विकटाय नमः विघ्नराजाय नमः विनायकाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः पालचन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः हेरम्बाय नमः स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रदायिकाय नमः महागणाधिपतिदेवताय नमः षोडशनामपूजां समर्पयामि बलाय नमः धूपमाग्रापयामि वनस्पतिर्भवेद्नानागण्डेषु संयतः आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यत बलाय नमः धूपमाग्रापयामि साध्यं त्रिव्यक्तिं युक्तं वन्दिना योजितं प्रियं गृहानमङ्गलं दीपं त्रैलोक्यतिमरापः भर्त्या दीपं प्रयत्यां देवाय परमात्मने त्राहिमान्दर्गाद्गौरादिव्यज्योतिर्नमोऽस्तुते स्थापित दीपं दर्शयामि नैवेद्यं ओं भूर्भुवस्सवः बొట్టుపెట్టి గంధం పెట్టి కుంకుమ పెట్టి నైవేద్యం ఓం భూర్భువస్సవः దాంట్లో కొట్టండి సార్ ప్లేట్లో కొట్టి అంతే అంతే అలాగే అలాగే ओम आपोहिष्टाम जोपवस्थान ऊर्ज्यतराधन महिरणदिक्यरेजोवस्य परमोर्धस्य बाजे देहनः